The fifth Stabakam is known as Kataksha Stabakam. It has 64 slokams that salute the power of Alamelu Manga's katakshams or glances. The poet points out that even a minuscule of Piratti's side glances is equal to the full glance of our Lord in conferring great sthanams or exalted positions for the Devas like Rudra, Brahma and Shiva. Her Mangala Drishti confer in one instant 7 kinds of auspiciousness, such as birth in good vamsham, sadbuddhi, limitless wealth, poetic skills, moksham, good progeny, and kirti. Those glances removes even the bad Brahmalipi on one's skull. The power of her enchanting kataksham on her Lord makes him subjugated to her control and lets him forget his erstwhile anger toward the jivans that transgressed his shastrams. The jivans' apacharams are now overlooked and they gain moksham due to the Vashikaran Shakti of Alamela Manga's katakshams. श्रीमद्वेङ्कटाध्वरिविरचिते श्रीलक्ष्मीसहस्रे कटाक्षस्तबकः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। लक्ष्मीवदनलावण्य सुधोदधिकृतोदयः कल्पवृक्षः कटाक्षात्मा काङ्क्षितानि करोतु नः। लक्ष्मीवदनलावण्य सुधोदधिकृतोदयः कल्पवृक्षः कटाक्षात्मा काङ्क्षितानि करोतु नः। क्षमाकुमारी क्षणमीक्षणं त्वं यदृच्छयान्यस्यसि यस्य जन्तौ स ईक्षणानां त्रयमष्टकं वा सहस्रकं वा सहसा दधाति। अम्बस्तोका लोकसुधासीकरलेशैः अङ्गं जन्तोरार्द्रयसे यस्य स एषः। हस्तात् स्वीयात् वारणमस्ताच्च गलद्भिः दानाम्बोभिः पङ्किलगेहां कणभूस्यात्। त्वद्वीक्षणामृतकणोऽपि नयेषु तेषां सद्मानि जीर्णशिथिलच्छदिराप्तिरक्तैः अभ्रच्युतै उदकबिन्दुभिरश्रुमिश्रैः जम्बालितानि जगदम्ब चिरं भवन्ति। कनकशिबिकारूढा प्रौढाधिराज्यपदे स्थिताः कतिचिदतुलमन्या धन्याश्चरन्ति यदिन्दिरे। यदपि च वहन्त्येनान् दीनाः परे फलमम्ब तत् त्वयमपि तव स्तोका लोकान् वयव्यतिरेकयोः। जडं मामप्यार्थं जननि शिशिरापाङ्गविसरैः कृपापूरस्मेरैः क्षणमिह कृतार्थी कुरु मुदा। ततः को वा दोषस्तव भवति दैत्यारिदयिते मरौ वा मेरौ वा भगवति समं वर्षति घनः। द्वारि द्वारि दुरीशकिङ्करकृतैः आतङ्कदैहुङ्कृतैः अप्युच्चैरतिमात्रवेत्रपरुषा घातैरनुच्छाटितः। दुर्दारिद्र्यदशा पिशाच निचयो दूरात्समुत्सार्यते। देवित्वत् करुणाकटाक्षतटिनी स्नानार्जवेनाधुना। शुचौ वंशे जन्म श्रुतिनयमतिर्मातरतुला विकम्पा सम्पत्तिः विशदमविगीता च कविता। प्रपत्तिर्दैत्यारौ हितपरमपथ्यं शुभयशः विवर्ता सप्तामी ध्रुवमसदृशां तावकदृशाम्। अलमलमनुसृत्य स्वामिनि ज्ञानहीनान् अकलितबहुमानानन्वहं किं पचानाम्। शरणमुपगतं मां चारुकारुण्यतुङ्गैः स्नपय जननि सम्पन्नृत्तरङ्गै अपाङ्गैः। कृती वसुमतीपतीन् कृतचटुस्तवः सेवतां दिशस्फुटमटाढ्यतां दिशतु धातु वादेदृशम्। जपत्वपि मनोन् बहून् जलनिधे सुतेयस्तु ते दृशामिह दयास्पृशाम् अविषयो दरिद्रातिसः। कृपणदशा पिशाच गणमोचन वेत्रलताः मधुरिपुभक्तिवल्लि परिवृद्धि सुदम्बुदराः हृदयतमो विमोक्ष हिमधामकराः कमले भगवति नः पुनन्तु भवदीय कटाक्षलवाः। उदीता दुग्धाब्धेः कुवलय परीतापशमने पदे विष्णोर्भान्ति रजनिचरचक्रव्यसनदा दिशन्ति सार्वज्ञं भजति शिरसा क्वापि कमले शुभालोकैः शोकं हरतु शशिलेखेव भवति। दूराजावसथाभिधाननिरयद्वारग्रजाग्रन्नरद् क्रूरालापशराहतिव्यतिकरं दूरान्निराकुर्वती। पारावारसुते तरङ्गयमयि स्मेराम्बुजस्पर्धिनी घोरापारसमस्तदुष्कृतपरी हाराय धीरादृशः। अघटितघटनापटीयसी ते हरिगृहिणिः प्रकटा कटाक्षरेखा स्थिरवसुमवनीपकं विधत्ते जननि वनीपकमेव हन्त जन्तुम्। नयने पणीन्द्रशयनेष्ठनायिके यदि नादधासि सुदिनब्जशोभने बलभेदनोऽपि न लभेत सम्पदम् मरुतामयेत मरुतामपि स्थली। करुणारसेन वरुणालयात्मजे मृतिमानमेत्य यदि मामवेक्षसे मलिनात्मनापि कलिना क्रियेत किम् मम किं करोतु यम किं करोपि वा। मामपाङ्गलहरी गरीयसी तावकी स्पृशतु देवकी स्नुषे अन्तकस्य तु रुषः कषायिता मा पतन्तु मयि दृष्टिवृष्टयः। बन्धुरगुणे कृपणबन्धुमनपायम् सिन्धुतनये तव कटाक्षमकरन्दम् इन्दुकरवृन्दजडचन्दनमहीभृत् कन्दरमरोच्छिशिरसुन्दरमुपासे। आर्तिं लुम्पत्वम्ब तवापङ्गसुधात्मा गङ्गा सैषा चित्रगतिर्वर्जितभङ्गा। नेत्री शोषं प्रत्युत पद्मे भवमेव प्राज्ञानां या भासितरूपं च विधत्ते। उच्चकोरकनवभ्युदयं ते वीक्षितं मनुमहे मकरन्दं यत्र तल्लगति षट्पदमन्त्रः तत्र भाति शतपत्रगृहे यत्। यक्षश्रीजननचणैस्तवावलोकैः लक्ष्मीश्रीक्षयपिशुना निरस्यमाना नाळिकासालिपिरप्यलीकलीना नाळिका भवति नृणां प्रतीपगत्या। दुग्धाब्धिगण्ये त्वदपाङ्गभृत्याः वित्ताधिपत्यादिपदाभिषिक्ताः हृत्तापयुक्तास्तव देव्यभक्ता मर्त्या जगत्यां विलपन्ति रिक्ताः। वीक्षितानि तव वारिधिकन्ये यत्र पालित जगन्ति लगन्ति चित्रमत्र सपरत्र च देहि देहि शब्दमपहाय चकास्ति। तव देवि पटुर्नटः कटाक्षः गुणवत्तालसदुच्छ्रयः स नूनम् ननु नर्तयते सरस्वतीं यः सततं संश्रितमञ्जुळस्य रङ्गे। भावत्कैर्भगवति कज्जलानुविद्दैः कृष्णो यैर्भवति विदुः कटाक्षपूरैः तल्लेशैरधिकतमश्रियां निदानैः मालिन्यं हरसि विचित्रमन्तरं नः। विकस्वरामोदभरं वितन्वती पुरो वसन्तं प्रतितागमञ्चिता कटाक्षवल्ली तव माधव प्रिये प्रसौत्यनन्तं सुमिताप्यसौ फलम्। न विप्रयोगि व्यसनाय कल्पते न मार्गणानां सहते च पञ्चताम् भवं जवात् प्रत्युतदन्दहित्ययं जयत्यपाङ्गस्तव चित्रमिन्दिरे। विकचकमलशोभा विभ्रमोद्भूतिसीमा विदुमिह सदुपास्यं तन्वती सुप्रसन्नम् शरदिव तव वीक्षा शार्ङ्गिणः प्राणकान्ते शमयतु किल मेघाटोपमुज्जृम्भितापम्। नित्यामेव विभूतिमम्ब ददतो निर्व्याजबन्धोर्भवत् दिव्यापङ्गलवस्य वर्णनविधौ को लब्धवर्णो भुवि। जुष्टो दृष्टिभिरष्टभिश्च तिसृभिः प्रायः सहस्रेण वा देवी द्वादशभिश्च दैवतगणो यस्मै चिरं तिष्ठते। तत्तादृक्षकटाक्षकङ्कटधर श्रीवेङ्कटाद्रीशितुः प्राणप्रेयसि भूयसीं प्रभजते शौर्याभिमुख्यश्रुतिम्। सत्कीर्त्या सहसामरोत्तमजयं प्राप्तः तवोपाश्रितः। वाग्बाणैर्न विहन्यते क्षितिभुजां निर्जित्य नित्यद्विषः। यावद्भावत्कवीक्षा विशति तनुभृतामिन्दिरे मन्दिरेषु व्यक्तं नृत्तं विधत्ते धनपति विभवादुत्तरा वित्तराजिः। द्वारे तारेश गौरास्तुरगपरिभृडा बन्धुरा सिन्धुरा वा गर्वाद्गुष्यन्त्यखर्वाभ्युदयमभिमुखं राजते राजतेजः। धन्यः कश्चिज्जगति विषयस्तव कालोकितानाम् अत्रामुत्राप्यखिल जननि प्राप्य गोत्राधिकृत्वम्। सत्सन्तानप्रभवसुमन सेवया मोदशाली जैत्रस्थानं किमपि भजति श्रीमदुच्छामरं च। शय्योत्थायं जननि धनिनां वासमासायमित्थं गत्वा गत्वाप्यनुदिनमनुच्छिन्न तृष्णोद्गमोऽहम्। हृद्यापाङ्गामिव भवदवप्लोषशान्त्यै रमे त्वाम् हृद्यापाङ्गां मधुरिपुवशीकारविद्ये प्रपद्ये। वितन्वन्त्यामिष्टं विविधमचिरादिक्षणलवैः भवत्यां जाग्रत्यां भगवति नरान् सेवितुमनाः। क्षरन्तीमभ्यर्णे कमलसुरभिस्वादु सलिलां स्रवन्तीमुल्लङ्घ्य शयति मृगतृष्णामतितृषा। अजीर्यधगनाशनं दृढगदाकरं देवि यत् पुराणमपि पूरुषं पुनरलङ्घनं पुष्यति। तदेतदिह पातु नस्तव कटाक्षदिव्यौषधं फणीन्द्रशयजीविके भव विपन्मयादामयत्। दुर्लङ्घसंसृतिदुरर्णवकर्णधाराः सम्पद्वधू सततनर्तनसूत्रधाराः अज्ञानकाननविदारकुठारधाराः पद्मे जयन्ति भवदीयकटाक्षधाराः। स्वादु शीतलदयारसपूर्णं सेवितं द्विजवरैरमृतोत्कैः देवि तावककटाक्षतटाकं विश्वतापविगमाय विगाहे। करुणया कलशोदधिकन्यके जढतमेष्ववलोकमघापहम् वितनुषे सकृदेश पुनस्तनोत्यनवलोकमधन्यदुरासदम्। देवि कटाक्षलवस्तव रिक्ते सम्पदमादिपदेऽपि निदत्ते सिन्धुकुमारि तथाप्यतमस्के सिद्ध्यति तत्र समाधिरदृप्ते। प्रागेव स्यात् प्रार्थितार्थस्य सिद्धिः पश्चादम्ब त्वत्कटाक्षोपलम्भः। दृष्टान्तो नस्तत्र ते दृष्टिपातात् प्रागम्भोधिं लङ्घयन् पवमानिः। वक्षोरक्षे शार्ङ्गिणस्थूललक्षे तत्तादृक्षे जाग्रति त्वत्कटाक्षे। सोनश्रीभिः सान्द्रगन्धे परोक्षे कुर्यादास्तामल्पधि कल्पवृक्षे। रचयति तव वीक्षा नूनमग्नेऽपि रक्षाम्। दुरितचरितभेदी देशिको मन्त्रवादी तदिह गलितमोहो द्रागयं पद्मगेहे। विषयरुचिपिशाची विक्रियाभिर्व्यमोची। जगदम्ब तवापाङ्गो जलजातशरः प्रपृष्टमधुकालः। कमले कथय कथं वा करोत्यसौ सर्वमङ्गलेनाप्तिम्। तिष्ठन्त्वष्ठमयेव भूसुतशनि पृष्ठाश्च दुष्टाग्रहाः। फालेकमपि लेलिखितु जगतः स्रष्टापि कष्टहं दशाम्। ते किं कुर्युरपाङ्गतो मयि सकृत् देवि त्वयाङ्गीकृते। नीहारो न करस्तमम्बरमणे लीलाम्भुजं भादते। विजयापजयौ रमे भवेताम् त्वदपाङ्गान्वयतद्विपर्ययाभ्याम्। अजयत्तव वीक्षया हनूमान् अधिलङ्कं विकटक्षरक्षसौघम्। प्रतिघोष्णमदीशितुर्न पद्मे भवदीक्षा विषयं प्रवेष्टुमीष्टे। त्वदपाङ्गसुधादृतस्तु शारी भवदग्निर्हनुमानिह प्रमाणम्। कटाक्षः प्रत्यूषे तव मिषति कंसारिदयिते। तमः शाम्यत्यन्तर्गतमपि च सूर्याकलनता। स्वयं दोषोन्मेषो विरमति पुनः सरसवन। श्रियः सम्पद्यन्ते दिवि च भविता भसनमपि। सुरभिस्तनुते तवावलोकः सुमनः सम्पदमम्ब भूमिजानाम्। अविपल्लवतां विधाय पुष्णात्यपि चामोदमदीप्तिकाननानाम्। कमले गभीरकरुणा जलधे त्वयि मन्दरक्षणविकासि हृदि। कलितोदया मृदुकटाक्षसुधा प्रथयत्यसौ सुमनसां प्रमदम्। प्रतिघानलं भुजगशैलपते प्रशमं नयन्त्यतितरं शिशिरा। कमलालये तव कटाक्षझरी विधुनोतु मे वृजिनतापभरम्। दृशोलेशं देया त्रियुगसखि देयं कियदिदं। महोदारायास्ते मम तु सुमहानेश विभवः। कणानत्र द्वित्रान् गणयति नवारां जलधरः। प्रपद्यन्ते शुक्तौ परिणतिममी मौक्तिकतया। विलेशय कलेशभू धरपति प्रिये त्वद्दया। तरङ्गितमपाङ्गितं धृतवतश्चिरं दृश्यते। विकस्वर पिकस्वर व्यतिकरस्फरन्निष्कुटम्। न तद्युवति नूपुरत् क्वणितसुन्दरं मन्दिरम्। नारायण प्रणयिनि त्वमपाङ्गदुग्ध। धाराभिराभिरभिषिञ्च दयम्भुदे माम्। स्मेरा नवध्य निरुपाख्य सुखं यतो मे। स्वाराज्यभाग्यमपि सेत्स्यति शाश्वतं तत्। भो भूप भूमौ भ्रम भीम पाप भूमेति मे मूर्ध्नि लिपिं विधातुः। पवर्गगर्भां परिमृज्य पद्मे लिखस्य पाङ्गैः अपवर्गगर्भान्। यं त्वं देवि निरीक्षसे यदुपते कान्ते दृशा तादृशा तत्र स्तोत्रगिरश्चरन्ति विदुषां तत्रैव चित्रागुणाः। तेनैव व्यपदेशमृच्छति कलं तस्मै मतिस्तिष्ठते द्रष्टा पृष्ठमरे स एव न पुनर्धन्यं तदन्यं विदुः। अपार संसार तपातपार्थी व्यपायदच्छायमपस्तदोषम् कृपामरन्तै शिशिरं रमे त्वत् अपङ्गकल्पद्रुमुपाश्रयामः। भावत्कमार्तिशमनं विरजातरङ्गं पश्याम्यपाङ्गमखिलाम्ब यदाप्लुताङ्गः। पीताम्बरा कलितदीप्तिपदं परार्ध्यं मुक्ताधिभूषितमुपेत्य मुदं दधाति। दुर्वर्णमर्णवसुते नमतं ललाटे लोकाम्बलुम्पति कटाक्षजरस्वदीयः। ते राजताभ्युदयिन पुनरुल्लसन्तीति एतत्करोति हृदि विस्मयमस्मदीये। देवि दुर्गतमरौ तव वीक्षा कालिका दिशति कञ्चन वृष्टिम् तस्य सिद्ध्यति सुकीर्तिरुदञ्जत् धीरसस्य विभवश्च ततः स्यात्। वरुणालय सार्वभौमकन्ये करुणाभङ्गमधुव्रतस्त्वदीयः मधुनाशनमेत्य वृद्धिमृच्छन् अधुना नीरज संगतिं विदत्ताम्। निद्राजुषां भवविषादमये निशीथे स्वपङ्गमर्पयसि शोभनमौषधं नः। चित्रं ततोऽपि जगदम्ब चिरं विनिद्रं वेत्स्यामहे विगतदुःखपदं प्रबोधम्। स्वालोकं शिशिरं चिराय नयसेयं जायमानं जनम् सम्पश्येन्मधुकालयेव सुमन सत्त्वावहस्तं ततः। पाथो जायतने रजंसि जनयन् वेधादृगोष्मागमः रौद्रालोकगणागमश्च तमसां कर्ता न तत्रास्पदी। प्रायः कञ्चिददृष्टवन्तमवनौ पद्मे दृशा स्वीयया संयोज्य प्रसभं क्षणेन तरुषे जन्तुं सहस्रेक्षणम्। आदित्सस्य सदृक्पदे त्रिदशनेत्राकारभाजं तमपि येनाङ्कस्वसरीदृशं घटयितुं ध्रागीशिषे दुर्घटम्। मुखरुचिसरित्तरङ्गाः स्मितसितशतपत्रलोककलभृङ्गाः सम्पन्नर्तनरङ्गाः जयन्ति जगदम्ब तवकापाङ्गाः। मुखरुचिसरित्तरङ्गाः स्मितसितशतपत्रलोककलभृङ्गाः सम्पन्नर्तनरङ्गाः जयन्ति जगदम्ब तवकापाङ्गाः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। इति श्रीमद्वेङ्कटाध्वरिविरचिते श्रीलक्ष्मीसहस्रे कटाक्षस्तबकः।